संपत्ति घर आवे, अष्टमी ते कनका। ओम जय जगदीश हरे। माता पिता तुम्हें शरण। प्रभु ओम जय जय स्वामी जय स्वामी जय समर्पयामि आरभ्यन्ते। नासाग्रे गजमुक्तिकं करतले वेणुकरे कङ्कणम् सर्वाङ्गे हरिचन्दनं सुललितं कण्ठे च मुक्तावली गोपस्त्रीपरिवेष्टित विजयते श्रीगोपालचूडामणि। ॐ नमो भगवते वासुदेवाय। तव चरणारविन्द जुगले सचन्दन सतत भक्ति पुष्पाञ्जलि समर्पयामि। ॐ पाषाण तरल पशुन कबल शुष्कतर पल्लव कालन्दे तटस्थ तथा जलचर मौन हरे कोकिलम् निस्तब्ध पवन विधून गमन ध्यान भग्न जोगिना उच्छर्ण व्रज कामिनी व्रज कुले श्रुत्वा च वंशेश्वना। ॐ नमो भगवते वासुदेवाय। तव चरणारविन्द जुगले सचन्दन सतत भक्ति पुष्पाञ्जलि समर्पयामि। ॐ वन्देऽहं हीन कर्मा तव कृत करणो वीतबद्ध प्रदीप्त ध्यानं ज्ञानं च नास्ति तव चरण सेवा वर्णयेत् जातमूढं पापाति कर्मजालये पतितमति सदा प्रार्थयेत् दीनबन्धो त्राहि त्राहि शरणं त्राहि त्राहि त्वमेवं शरणं श्रीनारायणं संश्रये। नमो भगवते वासुदेवाय। त्राहि त्राहि त्वमेवं तव पद शरणं वासुदेवां नमामि। ॐ नमो भगवते वासुदेवाय। तव चरणारविन्द जुगले सचन्दन सतत भक्ति पुष्पाञ्जलि समर्पयामि। मन्त्रहीनं क्रियाहीनं भक्तिहीनं जोगेश्वर यत् पूजितं मया देव परिपूर्णं तदस्तु मे। आवाहन न जानामि न जानामि तवार्चनम् सेवाकार्य न जानामि क्षमस्व परमेश्वर। हे कृष्ण करुणा सिन्धु दीनबन्धु जगत्पते गोपेश गोपिका कान्त राधाकान्त नमस्तुते। कृष्णाय वासुदेवाय देवकी नन्दनाय च नन्द गोपकुमाराय गोविन्दाय नमो नमः। आनन्द कृष्ण वन्दे जगत गुरु। ॐ नमो भगवते वासुदेवाय नमो नमः। स्वस्ति पुण्यां पुण्यां पुण्याम् एवमस्तु विज्ञापयामुच्यतं गोब्राह्मणेभ्यः शुभं भवतु राज्ञं प्रदान सुशान्ति भवतु। यस्य वेलायां भगवत वासुदेवस्य प्रतिकामनया तृतीयाह्निक पूजा कर्म समापने जदित्यादि जत् न्यूनं जचातिरिक्तं जदन्यथवा कृतं तत् सर्व इष्ट देवता भगवत वासुदेवस्य प्रतिकामनया परिपूर्णमस्तु। शुभं भवतु, शुभं भवतु, शुभानि भवतु। ॐ कायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना प्रकृते स्वभावात् करोमि यद्यत् सकलं परस्मै श्रीमन्नारायणायेति समर्पयामि। एतत् कर्म श्रीकृष्णार्पणमस्तु, श्रीकृष्णार्पणमस्तु, श्रीकृष्णार्पणमस्तु। स्वस्ति। ଜୟ ଜଗନ୍ନାଥ। ଓମ୍ ନମୋ ଭଗବତେ ବାସୁଦେବାୟ। ଏଟା ପୂଜା କେତେ କଣ କେତେ ବର୍ଷ ହେଲାଣି? ଏଇ କଣ ଚାଲିଛି? ଏଇ ଅନୁଷ୍ଠାନଟି ଏ ବର୍ଷକୁ 8 ବର୍ଷ ହେଲା ଚାଲିଛି। ଜୟ ଜଗନ୍ନାଥ। ଓମ୍ ନମୋ ଭଗବତେ ବାସୁଦେବାୟ। ଏ ପୂଜା ଅନୁଷ୍ଠାନଟି ଏ ବର୍ଷକୁ 8 ବର୍ଷ ଅନୁଷ୍ଠାନର ପୂଜା ପିଲା ଯାଇକି ଯେତେବେଳେ ପହଞ୍ଚିଲେ, ପ୍ରଥମ ବର୍ଷ ଆରମ୍ଭ କଲେ ପୂଜା, ପିଲାମାନେ ଯାଇ ପହଞ୍ଚିଲେ, ନନା ଆମେ ପୂଜାଟି କରିବୁ କୃଷ୍ଣ ପୂଜା। ଯାହା ହଉ, ଆମେ ସୁଚାରୁ ରୂପେ ପୂଜାଟି କରି ଆଉ ଏବେକୁ ଆଜକୁ 8 ବର୍ଷ ପର୍ଯ୍ୟନ୍ତ ଆମର ଏ ପୂଜାଟି ଚାଲିଅଛି। ଆଉ ଏ ଅନୁଷ୍ଠାନ ଦୀର୍ଘଜୀବୀ ହେଉ, ଅନୁଷ୍ଠାନର ସମସ୍ତ କର୍ମକର୍ତ୍ତାଙ୍କର ମଙ୍ଗଳ ବିଧାନ ହେଉ ଆଉ ବିଶ୍ୱର କଲ୍ୟାଣ ହେଉ। ବିଶ୍ୱ କଲ୍ୟାଣ, ମୁଖ୍ୟତଃ ବିଶ୍ୱ କଲ୍ୟାଣ ଉପଲକ୍ଷେ ଏ ପୂଜାଟି କରାଯାଉଛି। ସମସ୍ତଙ୍କର ସମାଜର ମଙ୍ଗଳ ହେଉ ଆଉ ସମସ୍ତେ ସୁଖରେ ରୁହନ୍ତୁ। ସର୍ବେ ଭବନ୍ତୁ ସୁଖିନଃ, ସର୍ବେ ସନ୍ତୁ ନିରାମୟ, ସର୍ବେ ଭଦ୍ରାଣି ପଶ୍ୟନ୍ତୁ, ମା କଶ୍ଚିତ୍ ଦୁଃଖ ଭାଗ୍ ଭବେତ୍। ସମସ୍ତେ ଈଶ୍ୱରଙ୍କର ଶରଣାପନ୍ନ ହୁଅନ୍ତୁ, ଈଶ୍ୱରଙ୍କ କୃପା ଲାଭ କରନ୍ତୁ ଆଉ ସମସ୍ତେ ସୁଖରେ ରୁହନ୍ତୁ, ଶାନ୍ତିରେ ରୁହନ୍ତୁ, ବିଶ୍ୱ କଲ୍ୟାଣ ହେଉ। ଏତିକି କହି ମୁଁ ଅନୁଷ୍ଠାନର ମୁଖ୍ୟ କର୍ମକର୍ତ୍ତା ସଞ୍ଜୟ ବାବୁଙ୍କୁ ବକ୍ତବ୍ୟ ଦେବା ପାଇଁ। ଜୟ ଜଗନ୍ନାଥ। ଏ ଅନୁଷ୍ଠାନଟି କେବଳ ଆମ କାଠପାଳ ନୁହଁ, ଆମ୍ବବାହାଳି ମିଶି ଦିଟାଙ୍କ ଗାଁର ପିଲା ଏ ଅନୁଷ୍ଠାନକୁ ଉତ୍ସାହିତ କରିଛନ୍ତି। 8 ବର୍ଷ ହେଲା ଏ ଅନୁଷ୍ଠାନ ଚାଲୁଅଛି। ତେଣୁ ଆମେ 12 ବର୍ଷ ପାଇଁ ସଂକଳ୍ପ କରିଛୁ ଏ ଅନୁଷ୍ଠାନକୁ ଆଗେଇ ନେବା ପାଇଁ। ଜୟ ଜଗନ୍ନାଥ। ଆମର ଚନ୍ଦ୍ରଶେଖର ଓଝା ଭାଇଙ୍କ ଚ୍ୟାନେଲକୁ ଲାଇକ୍ କରନ୍ତୁ, ସେୟାର କରନ୍ତୁ, କମେଣ୍ଟ କରନ୍ତୁ, ସବସ୍କ୍ରାଇବର କରନ୍ତୁ। ଜୟ ଜଗନ୍ନାଥ। ଜୟ ଜଗନ୍ନାଥ।